तत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम् वीरेशं तं नमाम्यहम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। न तौल्वलिभ्यः इति इदानीं सूत्रम्। निषेधविधायकं सूत्रम्। कस्य इत्युक्ते लुकः इञः प्राचाम् इति सूत्रेण यः लुग् विहितः तस्य लुकः निषेधः अनेन सूत्रेण उच्यते। सर्वे श्रोतुं शक्नुवन्ति खलु? आं अत्र महोदय। किञ्चित् नेट्वर्क् गतमस्ति, ब्राड्बैण्ड्, अतः दूरवाण्या चालयन् अस्मि। न तौल्वलिभ्यः, तौल्वल्यादिभ्यः परस्य युवप्रत्ययस्य लुक् न स्यात्। पूर्वेण प्राप्तः लुक् केन प्राप्तः इत्युक्ते इञः प्राचाम् इति सूत्रेण प्राप्तः, तस्य लुक् न भवति। नाम युवप्रत्ययस्य यः लुक् प्राप्तः सः लुक् न भवति इति तात्पर्यम्। अत्र न तौल्वलिभ्यः इति सूत्रमस्ति। तौल्वल्यादिभ्यः इति कथम् उक्तम्? तत्र गणपाठः कथं प्राप्तः इति चेत् तत्र तौल्वलिभ्यः इति बहुवचननिर्देशः अस्ति। यदि एकः एव शब्दः स्यात् तर्हि तौल्वलेः इत्येव वदेत्, न तौल्वलेः इति वदेत्। परन्तु अत्र बहुवचननिर्देशः अस्ति। न बहुवचननिर्देशस्य किं प्रयोजनम् इति चेत् गणपाठः इति। बहुवचननिर्देशात् एवं तौल्वल्यादिगणः इति ज्ञायते। तत्र तौल्वल्यादिगणे के शब्दाः सन्ति इत्युक्ते तौल्वली, धारणी, पारणी, रावणी, दैलिपि, दैवती, वार्कली, नैवती, नैवकी, दैवमित्री, दैवमती, दैवयज्ञी, चाफट्टकी, बैल्वकी, बैकी, वैंकी, आनुहारति, आनुराहति, पौष्करसादि, आनुरोहति, आनुति, प्रादोहनि, नैमिश्र, प्राडाहति, बान्धकी, वैशीति, आसिनासि, आहिंसि, आसुरी, नैमिषि, आसिबन्धकी, पौष्पिकारेणुपाली, वैकर्णी, वैरकी, वैहति। एवं एतावन्तः शब्दाः तत्र तौल्वल्यादिगणे वर्तन्ते। अतः एतेभ्यः सर्वेभ्यः युवप्रत्ययस्य लुक् न भवति इति। तर्हि रूपं किं भवति इति चेत् मूलं पश्यामः। तुल्वलः इति कश्चित् मूलपुरुषः। तुल्वलस्य
गोत्रापत्यम् इति तुल्वलस्य गोत्रापत्यम् इत्यर्थे तौल्वलिः इति रूपम्। नाम अतैन् इति सूत्रेण इन् प्रत्यये तौल्वलिः इति रूपम्। तौल्वलेः युवापत्यम्। तौल्वलि इति इदानीम् अतैन् इति इन् प्रत्ययान्तः। तौल्वलेः युवापत्यम् इत्यर्थे अत्र तौल्वलायनः यनिञोश्च इति हक् भवति। तौल्वलायनः इति रूपम्। नाम तुल्वलः इति मूलपुरुषः, तौल्वलिः इति गोत्रापत्यं नाम पिता, तौल्वलायनः इति पुत्रः। एवं रूपेण तत्र तौल्वलि इत्यस्मात् यः फक् प्रत्ययः उक्तः यनिञोश्च इति सूत्रेण तस्य युवप्रत्ययस्य फक् प्रत्ययस्य लुक् तत्र प्राप्तः। इनः प्राचाम् इति सूत्रेण लुक् प्राप्तः। कथं? गोत्रे यः इञ् नाम तौल्वलि इति यः इन् प्रत्ययान्तः तदन्तात् नाम इन् प्रत्ययान्तात् तौल्वलि इति शब्दात् यः युवप्रत्ययः यनिञोश्च इति फक् प्रत्ययः तस्य लुक् प्राप्तः इनः प्राचाम् इति सूत्रेण। यतोहि तच्चेत् गोत्रं प्राचां भवति इति उक्तम्। तत्र तुल्वलः इति यः अस्ति सः प्राच्यः कश्चित्, प्राच्यः प्राग्देशीयः कश्चित् महर्षि। तस्य गोत्रापत्यम् इत्यर्थे यः इन् प्रत्ययः कृतः तदन्तात् युवप्रत्ययस्य लुक् प्राप्तः इनः प्राचाम् इति सूत्रेण। नाम फक् प्रत्ययस्य लुक् प्राप्तः, परन्तु अनेन निषिध्यते। यतोहि तौल्वल्यादिगणे अयं शब्दः वर्तते। अतः तौल्वलि इत्यस्मात् यः यञञोश्च इति फक् प्रत्ययः कृतः तस्य लुक् न भवति। अतः तौल्वलायनः इति फक् प्रत्यये आयन् आदेशे तौल्वलायन तौल्वलायनिः इति रूपम्। तौल्वलायनः इति रूपम्। अतः तुल्वलः इति कश्चित् मूलपुरुषः, तौल्वलिः इति पिता, तौल्वलायनः इति पुत्रः। एवं रूपेण तत्र फक् प्रत्ययस्य लुक् न भवति, युवप्रत्ययस्य लुक् न भवति। यदि भवेत् तर्हि तौल्वलिः इत्येव अवशिष्येत। अतः तुल्वलस्य युवापत्यम् इत्यर्थे तौल्वलायनः इति रूपं भवति। इदानीं बालमनोरमाम् अवलोकयामः। न तौल्वलिभ्यः बहुवचनात् तौल्वल्यादीनां ग्रहणम् इत्याह। तौल्वलिभ्यः इति बहुवचनग्रहणात् तौल्वल्यादीनां ग्रहणं नाम तौल्वल्यादिगणस्य ग्रहणं भवति। नो चेत् एकवचनमेव पर्याप्तम् आसीत्। यदि एकस्यैव स्यात् लुकः निषेधः तर्हि न तौल्वलेः इत्येव पर्याप्तम् आसीत्। परन्तु बहुवचननिर्देशात् तौल्वल्यादिगणः अस्ति इति ज्ञायते। तत्र इदानीम् अनेके शब्दाः अस्माभिः पठिताः। तौल्वल्यादिभ्यः परस्य इति पूर्वेण नाम इनः प्राचाम् इत्यनेन प्राप्तः लुगनेन प्रतिषिध्यते इत्यर्थः। इनः प्राचाम् इति सूत्रेण युवप्रत्ययस्य यः लुक् प्राप्तः तस्य लुकः अनेन न तौल्वला न तौल्वलिभ्यः इति सूत्रेण निषेधः क्रियते। तुल्वल इति तुल्वलो नाम प्राच्यः कश्चित्, प्राग्देशीयः कश्चित् महर्षिः तस्य गोत्रापत्यं नाम तुल्वलस्य गोत्रापत्यं तौल्वलिः अतैन् इति सूत्रेण इन् प्रत्ययः। अनन्तरं तौल्वलेः अपत्यं युवा, तौल्वलेः अपत्यं कः भवति? सः युवा भवति। तर्हि तौल्वलायनः इति रूपं।
तत्र कथम् आयन् इत्युक्ते यनिञोश्च इति फक् प्रत्यये फक् प्रत्ययस्य युवक् प्रत्ययस्य लुक् नास्ति इयः प्राचाम् इति सूत्रेण यतोहि न तौलुलिभ्यः इति सूत्रेण निषेधः कृतः। इदानीं तत्र तत्त्वबोधिन्यां बहुवचननिर्देशात् गणपाठसामर्थ्याच्च आद्यर्थावगतिः इत्यभिप्रेत्य आह। तौल्वल्यादिभ्यः इत्युक्तं खलु। तौल्वलिभ्यः इत्युक्ते तौल्वल्यादिभ्यः इति आदिशब्दः कथं प्राप्तः इति चेत् बहुवचननिर्देशात् अथवा गणपाठसामर्थ्याच्च। तौल्वल्यादिगणः पाणिनिना कृतः, गणपाठः अपि पाणिनिना कृतो वर्तते। अतः गणपाठात् अपि गणपाठसामर्थ्यादपि ज्ञातुं शक्यते अत्र गण अन्येपि शब्दाः सन्ति। तौल्वली इति शब्दं परित्यज्य अन्येपि शब्दाः सन्ति इति ज्ञायते। तदभिप्रेत्याह तौल्वल्यादिभ्य इति दैवमित्री, दैवयज्ञी, श्वाफल्की, आसुरी, नैमेषी, पौष्करसादी, वैकर्णी इत्यादि तौल्वल्यादिः इत्यादि शब्दाः। इतोपि इदानीं पठिताः बहवः शब्दाः तत्र वर्तन्ते इत्यर्थः। अवगतम्? अस्य सूत्रस्य विषये कोऽपि सन्देहः अस्ति वा? न तौल्वलि बहु विचाराः अत्र न सन्ति। कस्यापि कोऽपि सन्देहः अस्ति? नास्ति। नास्ति महोदय। अ, नास्ति, सन्देहः नास्ति। ओके, तर्हि अग्रे गच्छामि। फक् फिञोरन्यतरस्याम् इति सूत्रम्। फक् फिञोः, फक् च फिञ्च, फक् फिञौ तयोः, फक् फिञोः इति द्वन्द्वसमासः। अन्यतरस्याम् इति विकल्पार्थकम् अव्ययम् वा इत्यर्थः। फक् फिञोः विकल्पेन भवति। किं विकल्पेन भवति? लुक्। तत्र यूनि लुक् इति सूत्रात् लुक् इति अनुवर्तते। यूनि लुक् इति सूत्रमेव अनुवर्तते। अतः नाम युवप्रत्ययस्य लुक्, युवार्थे विद्यमानस्य प्रत्ययस्य लुक् कदा इत्युक्ते यथा पूर्वमुक्तं यूनि लुक् इत्यत्र अजादौ प्राग्दीव्यतीये विवक्षिते युवप्रत्ययस्य लुक् इति उक्तमासीत् पूर्वं। यूनि लुक् इति सूत्रे अजादौ प्राग्दीव्यतीये प्रत्यये विवक्षिते युवप्रत्ययस्य लुक् स्यात् इति। सः लुक् यदि फक् पुनः फिन् इति प्रत्ययो स्तः तर्हि विकल्पेन इत्यर्थः। योनि लुक् इति सूत्रेण विधीयमानः लुक् विकल्पेन भवति इति तात्पर्यम्। योनि लुक् इति नित्ये लुकि प्राप्ते विकल्पार्थं सूत्रम्। योनि लुक् इति नित्ये लुकि प्राप्ते युवप्रत्ययस्य नित्ये लुकि प्राप्ते विकल्पार्थम् एतत् सूत्रम्। कात्यायनस्य छात्राः कातीयाः, कात्यायनीयाः इति तत्र रूपद्वयं भवति। एवमेव यस्कस्य आपत्यं यास् शिवाद्यन् तस्यापत्यं युवा यास्कायनिः अणोद्विचः इति फिन् तस्य छात्राः यास्कीयाः यास्कायनीयाः इति रूपद्वयम्। अक्फिनोः सत्त्वे कात्यायनीयाः यास्कायनीयाः इति रूपम्। अक्फिनोः लुकि कातीयाः यास्कीयाः एवं रूपेण रूपं भवति।
इदानीं कात्यायनीय इति कथं भवति चेत् कतस्य गोत्रापत्यं कात्यः तत्र इदानीं बालमनोरमाम् अवलोकयामः स्पष्टं लिखितमस्ति तत्र अथ प्रकृतं चातुर्थिकं लुग्विधिम् अनुसरति नाम चातुर्थिकं लुक् इत्युक्ते चातुर्थिकस्य यूनः अपत्यस्य लुक् इत्यर्थः यथैव अनुसरति इति फक् यूनित्येव इति यूनिलुक् इति पूर्वसूत्रमनुवर्तते यूनिलुक् इत्युक्तः लुक् फक् वा स्यात् यूनिलुक् इति सूत्रेण यः लुक् उक्तः सः फक् विकल्पेन भवति इति तात्पर्यम् तदाह पूर्वेणेति हम्म, कात्यायनस्य इति कात्यायनस्य इति कथं कात्यायनशब्दः कथं भवति इत्युक्ते कतस्य गोत्रापत्यं कात्यः नाम तत्र गर्गादिभ्यो यञ्त्रेण गर्गादिगणे कतशब्दोऽपि वर्तते कतः इति कश्चित् ऋषिः महर्षिः तस्य गोत्रापत्यं कात्यः कात्यस्य अपत्यं युवा कात्यायनः तत्र यञ्ञोश्च इति सूत्रेण फक् प्रत्यये कात्यायनः कात्यायनस्य युवापत्यम् अपत्यं युवा कात्यायनः इति भवति कात्यायनस्य छात्राः इत्यर्थे कात्यायनस्य छात्राः इति चेत् तत्र तस्येदमित्यनुवृत्तौ वृद्धाच्छः इति छः ईयादेशः कात्यायनस्य छात्राः इत्यर्थे विवक्षिते तस्येदमित्यनुवृत्तौ वृद्धाच्छः इति सूत्रेण छप्रत्यये ईयादेशे ये विवक्षिते इति उक्तं खलु युनिलुक् इत्यत्र अतः अजादौ प्राग्दिव्यतीये नाम छस्य ईयादेशे विवक्षिते इदानीं कात्यायन इत्यत्र यः फक् प्रत्ययः उक्तः तस्य फक् प्रत्ययस्य लुक् भवति लुकि सति किम् अवशिष्टं तत्र कात्य इत्येव अवशिष्टं कात्य इत्यस्मात् यः फक् प्रत्ययः कृतः तस्य लुक् भवति इति उक्तं यदा अजादिप्रत्ययः अग्रे विवक्ष्यते इदानीं तु अजादिप्रत्ययः नाम छप्रत्ययः इदानीं न कृतः अग्रे करिष्यते अतः छप्रत्यये विवक्षिते नाम छप्रत्ययः क्रियते चेत् अवश्यम् ईयादेशो भवत्येव अतः अजादि प्राग्दिव्यतीयः प्रत्ययः भविष्यति अतः इदानीमेव तत्र फक् प्रत्ययस्य विकल्पेन लोपः फक् प्रत्ययस्य लोपः भवति चेत् कात्य इत्येव नाम कात्यायनस्य छात्राः नाम कात्यस्य युवापत्यम् इति युवप्रत्ययस्य फक् प्रत्ययस्य विकल्पेन लुकि कात्य अग्रे छप्रत्ययः ईयादेशः तर्हि कात्य ईय इति स्थिते यस्येति च इति सूत्रेण अकारलोपे कात्यु ईय इदानीम् आपत्यस्य च तद्धितेनाति इति सूत्रेण यकारलोपे कात् ईय योजनेन कातीय बहुवचने कातीयाः इति रूपं छात्राः खलु कातीयाः इत्युक्ते कात्यायनस्य छात्राः इत्यर्थः कतस्य गोत्रापत्यं कात्यः कात्यस्य युवापत्यं कात्यायनः कात्यायनस्य छात्राः इति अर्थः यदा विवक्ष्यते तदा तत्र कात्यशब्दात् यः फक् प्रत्ययः कृतः यञ्ञोश्च इति सूत्रेण तस्य फक् प्रत्ययस्य लुग् भवति लुग् भवति चेत् कात्य
अग्रे छप् प्रत्ययः इदानीं भविष्यति। छप् प्रत्यये इयादेशे कात्य ईय इति जातम्। इदानीम् अकारस्य यस्येति चेति लोपे यकारस्य आपत्यस्य च तद्धितेनादि इति लोपे कात् ईय कातीय अनन्तरं विभक्तिकार्ये कातीयाः इति रूपम्। यदा फक् प्रत्ययस्य लोपः लुक् भवति फक्पिञोरन्यतरस्यामि सूत्रेण विकल्पेन तदा कातीयाः इति रूपम्। यदा फक् प्रत्ययस्य लोपो न भवति तदा कात्य फक् कात्य आयन कात्यायन तस्मात् वृद्धा च छप्रति यादेशे कात्यायन ईय यस्येति च इति आकारलोपे कात्यायन ईय कात्यायनीय विभक्तिकार्ये कात्यायनीयाः इति रूपं भवति। एवमेव अपरम् उदाहरणं तत्र दीयते। एवञ्च फकः लुगभावे तु कात्यायनीयाः इति रूपम् इत्यर्थः। तदेव बालमहारायां लिखितम्। फकः लुकि कृते कातीयाः फकः लुगभावे कात्यायनीयाः इति तत्र रूपद्वयं भवति। एवमेव यास्कायनिः इति रूपं भवति। कथं तत् इत्युक्ते यस्कस्य अपत्यं नाम यस्कस्य युवापत्यम् इति गोत्रापत्यम् यस्कस्य गोत्रापत्यं यास्कः यतोहि अत्र गर्गादिभ्यो यञ् इति न भवति। अत्र शिवादिभ्योऽण् अत इन् इति सूत्रं बाधित्वा शिवादिभ्योऽण् शैवः गाङ्गः इतिवत् अत्रापि यस्कस्य अपत्यं गोत्रापत्यं पुमान् यास्कः इति भवति। शिवादिभ्योऽण् इति सूत्रेण गोत्रापत्ये तत्र अण् प्रत्ययः। यास्कस्य अपत्यं युवा यास्कायनिः इति यास्कशब्दात् फिञ् प्रत्ययः अणोद्व्यचः। यास्क इति द्वेच् वर्तते। यास्क इति शिवादिभ्योऽण् इति अण्णन्तः वर्तते। अतः द्वेचः अण्णन्तात् यास्क इति शब्दात् तत्र फिञ् प्रत्यये यास्कायनिः इति रूपम्। इदानीं यास्कायनेः छात्राः इति विवक्षितम्। यास्कायनेः छात्राः इति यदा विवक्ष्यते तदा यास्कायनी इति तत्र वृद्धाच्छः इति छप्रत्ययः प्राप्यते। तर्हि इदानीं यास्कशब्दात् यः फिञ् प्रत्ययः अणोद्विचः इति सूत्रेण फिञ् प्रत्ययः कृतः तस्य लुक् विकल्पेन भवति। लुक् भवति चेत् यास्क ईय इति जातम्। इदानीं यस्येति च इति अकारलोपे यास्कीयः यास्कीयाः इति बहुवचने रूपं भवति। यदा फिञ् प्रत्ययस्य लुक् न भवति तदा यास्क फिञ् यास्क आयनि आयनादेशे आयनि यास्क आयनि अकारलोपे यास्कायनि। इदानीं छप्रत्यये ईयादेशे यास्कायनि ईय पुनः इकारस्य लोपे यास्कानि यास्कायनीय कृत्वे विसर्गे यास्कायनीयाः इति रूपम्। यास्कायनीयाः इति रूपं भवति। एवञ्च तत्र उदाहरणद्वयम् उक्तम्। एकं हक् प्रत्ययस्य एकम् इन् प्रत्ययस्य इति। इदानीं बालमनोरमाम् अवलोकयामः। यस्कस्य इति यस्कस्य गोत्रापत्यमित्यर्थे अत इन् इति इञपवादः शिवाद्यण् इत्यर्थः। अत इन् इति यस्क इति शब्दात् इन् प्रत्ययः प्राप्तः गोत्रापत्ये परन्तु शिवादिभ्योऽण् इति विशिष्य अण् प्रत्ययः शिवादिगणशब्दानाम् उक्तः। अतः इञः अपवादत्वेन अण् प्रत्ययो भवति। अतः यास्क इति रूपं सिद्धम्।
अण् प्रत्ययान्तः अस्ति इति कारणेन तत्र यञोश्च इति फक् न भवति। अतः अणोद्विजः इति सूत्रेण फिन् भवति, येन यास्कायनिः इति रूपं तस्य छात्रः इत्यर्थे एवं यास्कायनीयाः। तस्य इति तस्य नाम यास्कस्य अपत्यं युवा इत्यर्थे। अणोद्विजः इति फिनि आयन्नादेशे यास्कायनिः इति रूपम् इत्यर्थः। तस्य छात्राः यास्कायनेः छात्राः इत्यर्थे तस्येदमित्यनुवृत्तौ ऊर्ध्वाच्छः इति छप्रत्ययः, तस्य छप्रत्ययस्य इयादेशः यास्कायनीयाः इति रूपम्। अत्र छात्रार्थकच्छप्रत्यये विवक्षिते युवार्थकफिनः लुकि यस्येति च इति अकारलोपे यास्कीयाः इति रूपमित्यर्थः। स्पष्टं लिखितमस्ति अत्र बालमनोमायाम्। एवञ्च अ, यास्कायनीयाः यास्कीयाः इति तत्र रूपद्वयं, कातीयाः कात्यायनीयाः इत्यपि रूपद्वयं भवति। तु बोधिन्यां किमपि नास्ति। कातीयाः इति न कात्यायनस्य इति कतस्य गोत्रापत्यं कात्यः गर्गादित्वाद् ततः यूनि यजनोश्च इति फक्। कातीयाः इति आपत्यस्य च तद्धिते नातीति अलोपः। एतावदेव तत्र अस्ति। इदानीम् अत्र कोऽपि सन्देहः अस्ति फक् फिनोरन्यतरस्याम् इति सूत्रविषये? कोऽपि सन्देहः अस्ति वा? हम्म, स्पष्टम्? स्पष्टं स्पष्टं हम्म, एवमेव अग्रे इदानीं मुख्यं सूत्रम् आरभ्यते। सामान्यं सूत्रं तस्यापत्यं, तस्य अपत्यम् इति अर्थनिर्देशः क्रियते। तस्य अपत्यं, तस्य अपत्यं। षष्ठ्यन्तात् कृतसन्धेः समर्थात् अपत्ये अर्थे उक्ताः वक्ष्यमाणाश्च प्रत्ययाः वा स्युः। ते तस्यापत्यम् इत्यर्थे उक्ताः वक्ष्यमाणाश्च प्रत्ययाः विकल्पेन भवन्ति, यतोहि समर्थानां प्रथमाद् वा इति अस्ति। समर्थानां प्रथमाद् वा। अत्र अत्र समर्थानाम् इत्युक्ते कृतसन्धिकार्यत्वम् इति उक्तम्। अतः कृतसन्धेः इति उक्तवान्। समर्थात् इत्युक्ते समर्थः पदविधिः इति अस्ति, एकार्थीभावसामर्थ्यं विवक्षितम्। एवं तस्यापत्यमिति तत्र अपत्यार्थः अस्ति। तस्य इति षष्ठ्यन्तं पदम्। अतः षष्ठ्यन्तात् शब्दात्, षष्ठ्यन्तात् पदात्, कृतसन्धेः पदात्, समर्थात् पदात्, अपत्ये अर्थे उक्ताः वक्ष्यमाणाश्च। नाम एतावत्पर्यन्तम् अस्माभिः तत्र गोत्रापत्यमिति उक्तम्, अपत्यमिति उक्तं, युवापत्यमिति उक्तम्। एवं रूपेण अपत्यमिति उक्तमस्ति। तस्य अपत्यं मूलपुरुषस्यापत्यम् अथवा गोत्रस्यापत्यम् अथवा युवनः अपत्यम्, एवं रूपेण सामान्यरूपेण अत्र तस्यापत्यमिति निर्देशः कृतः अस्ति। अतः तस्यापत्यमिति सामान्यार्थनिर्देशः। इदानीं बालमनोरमायां तस्यापत्यं तद्धिताः इति प्रत्ययः परश्च इति च अधिकृतं। तद्धिताः इति अधिकारसूत्रमस्ति, प्रत्ययः इति अधिकारसूत्रमस्ति, एवमेव परश्च इत्यपि अधिकारसूत्रमस्ति। एतत् सर्वमपि अनुवर्तते। एवमेव समर्थानां प्रथमाद्वा इत्यपि तत्र अनुवर्तते।
तच्छब्दः सर्वनामतया बुद्धिस्थपरामर्शित्वात् उपग्वादि सर्वविशेषबोधकः। तस्य उपग्वादेः अपत्यमित्यर्थे तद्धिताः प्रत्ययाः परे भवन्ति इति लभ्यते। तत्र तस्य अपत्यमिति उक्तम्। कस्य अपत्यम् इत्युक्ते विशिष्य तत्र यानि प्रातिपदिकानि अथवा यानि पदानि उक्तानि पूर्वसूत्रेषु अथवा उत्तरसूत्रेषु च तानि प्रातिपदिकानि गृह्यन्ते इति एकः अर्थः। अपरः यत्र विशिष्टप्रातिपदिकं नास्ति तादृशमपि प्रातिपदिकं स्वीकर्तुं शक्यते। यथा उपगोः अपत्यम् इति उच्यते। उपगोः अपत्यम्। उपगु इति शब्दः एतावत्पर्यन्तं कुत्रापि गणे नास्ति, कस्मिन्नपि सूत्रे नास्ति, इदानीमपि नास्ति, अग्रेपि नास्ति। अतः अयं कश्चन सामान्यशब्दः। अतः तस्य इति पदेन सर्वोऽपि शब्दः स्वीकर्तुं शक्यते, कोऽपि वा शब्दः स्वीकर्तुं शक्यते। परन्तु सः शब्दः कृतसन्धिः भवेत्, समर्थः भवेत्, षष्ठ्यन्तः भवेत्। तदा एव अनेन सूत्रेण तत्र सामान्येन इदानीं कोऽपि प्रत्ययः नास्ति चेत् प्राग्दीव्यतोण् इति अस्ति, अतः अण् प्रत्ययो भवति इति तात्पर्यम्। अतः प्राग्दीव्यतोण् इत्यपि अत्र अधिक्रियते। एवञ्च तच्छब्दः सर्वनामतया, तच्छब्दः सर्वनाम वर्तते। अतः बुद्धिस्थपरामर्शित्वात् इत्युक्ते तस्य, कस्य, सर्वस्य, कस्यापि वक्तुं शक्यते। अतः इदमित्थम् अयमेव इति तत्र विशिष्य ग्रहणं कर्तुं नैव शक्यते। यतोहि तस्य इति सर्वनामशब्दः। सर्वनाम इत्युक्ते किं? सर्वेषां नाम, न कस्यापि नाम। अतः सः, एषः, तत्, एतत् इत्युक्ते तद् कस्यापि वक्तुं शक्यते। अतः सर्वनाम इति उच्यते। प्रोनौन् सर्वनाम नाम सर्वेषां नामानि सर्वनामानि इति भाष्यम्। अतः तस्य इति सर्वनामशब्दः अस्ति इति कारणेन कस्यापि ग्रहणं कर्तुं शक्यते। अत एव तत्र बुद्धिस्थपरामर्शित्वात् उपग्वादि सर्वविशेषबोधकः। उपग्वादि इत्युक्ते आदिपदेन ये ये उक्ताः शब्दाः, ये अनुक्ताः शब्दाः, ते सर्वेपि स्वीकर्तुं शक्यन्ते इति तात्पर्यम्। तस्य, तस्य अपत्यं, तस्य इत्युक्ते कस्य? उपग्वादेः अपत्यम् इत्यर्थे तद्धिताः प्रत्ययाः परे भवन्ति इति एतावता सिद्धम्। तर्हि तस्य अपत्यम् इत्यर्थे नाम उपग्वादेः अपत्यम् इत्यर्थे तद्धितप्रत्ययाः भवन्ति इति उक्तं। तर्हि कस्मात् तद्धितप्रत्ययाः भवन्ति, कस्मात् परे भवन्ति इत्युक्ते कस्मात् परे प्रत्ययाः भवन्ति इत्याकाङ्क्षायां समर्थानां प्रथमाद्वा इत्यधिकारात् प्रथमोच्चारितात् समर्थात् तच्छब्दलब्ध उपग्वादेरिति लभ्यते। कस्मात् परे प्रत्यया भवन्ति इत्याकाङ्क्षायां समर्थानां प्रथमाद्वा, प्रथमात् इत्यपि अस्ति। समर्थानां कृतसन्धिकार्याणां पदानां मध्ये यत् प्रथमं पदमस्ति सूत्रे, तस्यापत्यमे सूत्रे किं प्रथमोच्चारितं पदं? तस्य इति। ततः प्रथमोच्चारितात् नाम समर्थानां प्रथमाद्वा इति अधिकारसूत्रेण प्रथमाद् इति उक्तम्। अतः प्रथमोच्चारितात् समर्थात् तच्छब्दलब्ध उपग्वादे, तस्य इति कस्य? उपगोः इति उक्तम्। अतः उपग्वादेः अपत्यम् इति अर्थे उपग्वादिशब्दात् प्रत्ययो भवति, परो भवति। नाम प्रत्ययः नाम अत्र अण् प्रत्ययो भवति इति तात्पर्यम्। अत्र कस्मादिति समर्थात् नाम उक्तं खलु, समर्थात् प्रथमोच्चारितात् उक्तं। तत्र समर्थं प्रथमोच्चारितं किं भवति इति चेत् प्रातिपदिकं। यतोहि या प्रातिपदिकात् इति प्रातिपदिकात् इत्यपि अधिकारो वर्तते। प्रातिपदिकात् इत्यधिकृतं
अतः प्रातिपदिकात् तस्यापत्यमित्यर्थे षष्ठ्यन्तात् समर्थात् कृतसन्धिकार्यात् तत्र अण् प्रत्ययो भवति इति तात्पर्यम्। प्रातिपदिकादित्यधिकृतं घकालतलेषु कालनाम्नः इति तरप् तमप तरप् तमतनेषु तद्धितेषु परतः सप्तम्याः अलुग्विधानात् सुपः तद्धितोत्पत्तेः ज्ञापितत्वात् सुप्शिरस्कात् प्रातिपदिकात् इति लभ्यते इति तत्र लिखितम्। घकालतनेषु कालनाम्नः इति वर्तते। नाम तेन किमुक्तं तरप् तमप् तनेषु घकालतनेषु इति अस्ति। तरप् तमप् तनेषु तद्धितेषु परतः सप्तम्याः सप्तम्याः अलुग्विधानात् सप्तम्याः विभाषा अलुक् स्यात् इति उक्तम्। घे काले तने इति तत्र उदाहरणं पूर्वाह्नेतरे यतोहि तरप्तमपौ घः इति अस्ति अतः घे परे इत्युक्ते पूर्वाह्नेतरे पूर्वाह्नतरे तत्र सप्तम्याः अलुक् उक्तः विकल्पेन। एवमेव काल इत्युक्ते पूर्वाह्न काले पूर्वाह्णे काले एवं पुनः कालशब्दे परे। एवमेव तन तन शब्दे परे पूर्वाह्णे तने पूर्वाह्नतने इति विकल्पेन तत्र लुक् उक्तः घकालतले तनेषु कालनाम्नः इति सूत्रेण। अतः तरप्तमतनेषु तद्धितेषु परतः सप्तम्याः अलुग्विधानात् सुपः तद्धितोत्पत्तेः ज्ञापितत्वात् नाम अत्र तरवित्यादिपदेषु सप्तम्याः अलुग् उक्तम्। सप्तम्याः अलुग् इत्युक्ते यदि केवलं प्रातिपदिकात् तद्धितप्रत्ययः स्यात् तर्हि सुप् कुत्र भवति? सुप् न भवत्येव। सुप् न भवति चेत् तर्हि सप्तम्याः अलुक् इति कथं प्रवृत्तिः? अतः ज्ञायते ककालतनेषु कालनाम्नः इति सूत्रेण सप्तम्याः अलुग्विधानात् किं ज्ञायते इत्युक्ते तद्धितोत्पत्तिः सुबन्तादेव भवति। नाम प्रातिपदिकादित्यपि यद्यपि अधिकारः अस्ति तथापि तत्र सुबन्तादेव तद्धितोत्पत्तिर्भवति इति सिद्ध्यति। तेन सुप् शिरस्कात् प्रातिपदिकात् इत्यर्थः। प्रातिपदिकादिति कथं? यतोहि प्रातिपदिकानन्तरं सुप् भवति अनन्तरं तद्धितप्रत्ययः भवति चेत् तर्हि साक्षात् प्रातिपदिकात् तद्धितप्रत्ययः नास्ति खलु इति चेत् अत एव उच्यते तत्र सुप्शिरस्कात् प्रातिपदिकात् नाम सुप अग्रे वर्तते तस्मात् पूर्वं प्रातिपदिकमस्ति तादृशप्रातिपदिकात् अग्रे तद्धितप्रत्ययो भवति। अतः उपगोः अपत्यमित्यर्थे उपगु ङस् उपगु ङस् इत्यस्मात् तस्यापत्यमिति सूत्रेण अणुप्रत्ययः। यतोहि षष्ठ्यन्तात् सुबन्तात् प्रातिपदिकात् सुबन्तं प्रातिपदिकं नाम सुप्शिरस्कं प्रातिपदिकम् इत्यर्थः। सुपम् अग्रे कृत्वा यत् प्रातिपदिकं भवति तादृश सुप्शिरस्कात् प्रातिपदिकात् तत्र अण् प्रत्ययो भवति इति तस्यापत्यमित्यस्य तात्पर्यम्। नो चेत् घकालतलेषु कालनाम्नः इति सूत्रेण तत्र तरप्तमप्तनेषु प्रत्ययेषु तद्धितेषु परतः सप्तम्याः अलुग् विहितः। तर्हि सप्तम्याः लुक् केन प्राप्तः? सुपो धातु प्रातिपदिकयोः इति। यतोहि तद्धितान्तं प्रातिपदिकं भवति प्रातिपदिकस्य अवयवस्य सुपः लुक् भवति। लुकि प्राप्ते अलुक् इति उक्तम्।
अतः अलुक् चेत् तत्र अवश्यं सप्तमी भवति। सप्तमी भवति चेत् प्रातिपदिकं न भवति। प्रातिपदिकं न भवति चेत् कथं तर्हि तद्धितप्रत्ययः इति चेत् तत्र सुप्शिरस्कात् प्रातिपदिकात् इति व्याख्यानं। सुप्शिरस्कं प्रातिपदिकम् इत्युक्ते सुप् अग्रे वर्तते, तस्मात् पूर्वं प्रातिपदिकमस्ति इति कथनात् उपगु ङस् इत्यस्मादपि अत्र अण् प्रत्ययो भवति। यतः सुबन्तात् तद्धितोत्पत्तिः इति अर्थः सिद्ध्यति। सुप् च इह तस्येति प्रथमोच्चारिते पदे उपस्थितत्वात् षष्ठ्येव गृह्यते। ततश्च षष्ठ्यन्तात्, षष्ठ्यन्तात् सुप्शिरस्कात् प्रातिपदिकात्, षष्ठ्यन्तात् प्रातिपदिकात् इत्यर्थः। सामर्थ्यं कृतसन्धिकार्यत्वम् इति उक्तमेव। अतः अत्र सुप्चैः प्रथमोच्चारिते पदेव उपस्थितत्वात् षष्ठ्येव गृह्यते। तस्यापत्यमिति सूत्रे प्रथमोच्चारितं पदं किं? तस्य इति। तद् उदाहरणे किम्? उपगु ङस् इति। तत्र किमस्ति? सुप्शिरस्कं प्रातिपदिकमस्ति। अतः तस्मात् अण् प्रत्ययो भवति। अतः उपगु ङस् अण् इति स्थितिः। तस्याम् अवस्थायां प्रत्यधितसमासाश्च इति सूत्रेण प्रातिपदिकसंज्ञायां पुनः सुपोधातु प्रातिपदिकयोः इति सुपः लुकि उपगु अण् इति भवति। इदानीम् उपगु अ आदिवृद्धौ औपगु अ, पुनः ओर्गुणः इति गुणः भवति, अग्रे प्रक्रिया अस्ति। गुणे औपगो अ, अवादेशे औपगव, विभक्तिकार्ये औपगवः इति शब्दः सिद्ध्यति। प्रक्रियाम् अनन्तरं वदिष्यामि। इदानीं सामान्यरूपेण तत्र उपगोः अपत्यम् औपगवः इति रूपं सिद्ध्यति इति तात्पर्यम्। एवञ्च सर्वान् अधिकारान् मेलयित्वा तत्र तस्यापत्यम् इति सूत्रस्य कः अर्थः भवति, कः अर्थः भवति इत्युक्ते तस्य इति षष्ठ्यन्तं तत् प्रातिपदिकं, नाम सुप्शिरस्कं तत् प्रातिपदिकं, तत् कृतसन्धिकार्यमस्ति, समर्थमस्ति। समर्थं नाम तत्र विशिष्य एकार्थीभावसामर्थ्यं, विशिष्टैकार्थप्रातिपदिकादित्यर्थः। समर्थात् समर्थः पदविधिः इति परिभाषया लब्धमाह। समर्थादिति विशिष्टैकार्थप्रातिपदिकादित्यर्थः इति तत्र बालमनोरमायां लिखितम्। अतः समर्थः पदविधिः इति अस्ति। समर्थानां प्रथमाद्वा इत्यत्र सामर्थ्यं नाम कृतसन्धिकार्यत्वम् इति उक्तं। कृतसन्धिकार्यत्वमपि अस्ति। तत्र प्रथमोच्चारितात् षष्ठ्यन्तात् शब्दात् अपत्येऽर्थे प्रत्ययाः परे भवन्ति इति आहत्य सूत्रार्थः सम्पन्नः। समर्थादिति समर्थः पदविधिः इति परिभाषया लब्धमाह। समर्थादिति विशिष्ट एकार्थप्रातिपदिकादित्यर्थः। विशिष्ट एकार्थप्रातिपदिका। इदानीं तत्र उपगोः अपत्यम् औपगवः इत्यत्र केवलम् उपगुशब्दस्य अर्थः नास्ति। उपगु ङस् अण् इति समुदायस्य अर्थवत्वमस्ति। यतोहि उपगोः इत्येव प्रयोगः न क्रियते। उपगोः अपत्यम् इत्यर्थे औपगवः इति विशिष्टैकार्थः शब्दः प्रयुज्यते, विशिष्टैकार्थबोधकं पदं प्रयुज्यते। अतः तत्र विशिष्टैकार्थः विशिष्टैकार्थप्रातिपदिकादित्यर्थः। सुबन्तात् तद्धितोत्पत्त्या तद्धितविधीनां पदविधित्वात्। नाम पदयोः विधिर्वा पदस्य विधिः वा पदविधिरेव भवति। अतः सुबन्तात् तद्धितोत्पत्तिः इति कथनात् तद्धितविधीनां नाम तद्धितप्रत्ययानां पदविधित्वात्, पदविधिर्वर्तते। पदविधिरस्ति इति कारणेन समर्थः पदविधिः इति प्रवर्तते। सामर्थ्यं नाम किं? तत्र एकार्थीभावसामर्थ्यं विपेक्षाभावसामर्थ्यम्। एकार्थीभावसामर्थ्यं नाम किम् इत्युक्ते विग्रहसन्दर्भे पृथग् अर्थवत्वेन गृहीतानां शब्दानां समासे विशिष्य एकार्थप्रतिपादकत्वम्। अतः उपगोः अपत्यमिति पृथक् पृथक् अर्थः अस्ति चेदपि औपगवः इति विशिष्ट एकार्थबोधकत्वम् यदस्ति। औपगवः इत्यत्र पुनः उपगोः इति पृथक्, अण् इति पृथक् एवं रूपेण तत्र बोधः नास्ति। उपगु सम्बन्ध्यपत्यम् इति उपगु सम्बन्ध्यपत्याभिन्नः पुरुषः औपगवः एवं रूपेण तत्र औपगवः इति शब्दस्य विशिष्टैकार्थः वर्तते।
केवलम् उपगोः अपत्यम् इति विग्रहवाक्ये यथा पृथक् पृथक् अर्थः तथा अत्र नास्ति। अवगतम् एतावत्? महोदय सुप् शिरस्क इत्यत्र सम्यक्तया न अवगतं। शिरस्क इति पदेन किं वक्तुम् इच्छति? सुप् अग्रे अस्ति इति। सुप् उत्तरं सुप् सुप्रत्ययः अग्रे अस्ति इति। उपगु इत्यस्मात् ङस् प्रत्ययः खलु, अतः सुप् शिरस्कं पदं। शिरस् इत्युक्ते अत्र उपरि इति न, शिरसि इति नास्ति, अग्रे अग्रभागः इति। यथा तत्र शरीरे अग्रभागः शिरः भवति, तद्वत् तत्र अग्रिमभागः इति। तत्पदे अग्रिमभागः सुप् इत्यर्थः। तर्हि पदस्य एव प्रयोगं भवेत् किल अत्र सुप् शिरस् सत्यं इत्यत्र सत्यं तदेव सुप् सुप्शिरस्कं पदम् इत्युक्ते अधिकम् इत्युक्ते किं पदमेव खलु, सुबन्तं पदमेव। अत एव उपगु ङस् इत्येव स्वीक्रियते, षष्ठ्यन्तं पदं नाम तदेव। तर्हि प्रातिपदिक यथा वदतु महोदय। केवलं प्रातिपदिकात् तद्धितप्रत्ययः नास्ति। ज्ञाप्रातिपदिकात् इति प्रातिपदिकात् तद्धितोत्पत्तिः इति उच्यते। प्रातिपदिकात् प्रत्ययो भवति, परन्तु तत् मध्ये सुप् अपि भवति। सुप् भवति चेत् सुपः सुप् तु प्रातिपदिकं न भवति खलु। तर्हि कथं तत्र तद्धितप्रत्ययः इति चेत् सुप् शिरस्कं प्रातिपदिकम् इति व्याख्यायते। तर्हि यतोहि अत्र न भवेत् परन्तु तस्य लुक् भवति तावदेव। लुक् तु भवति, यतोहि तद्धितान्तत्वात् प्रातिपदिकसंज्ञा भवति। प्रातिपदिकसंज्ञा भवति सुपो धातु प्रातिपदिकयोः इति प्रातिपदिकस्य अवयवस्य सुपः लुक् भवति। परन्तु अत्र तद्धितान्तम् इतोपि न अभवत् किल। उपगु ङस् अण्, उपगु ङस् अण् इति वदामश्चेत् तद्धितान्तमेव। एवम् अन्तिमशब्दः एव न, तादृशं पृथक् पृथक् अपि तद्धितान्तं एवम् स्वीकर्तुं अवश्यम् अवश्यम्। शक्यते। अवगतम्। तद्धितप्रत्ययः अन्ते यस्य वर्तते स तद्धितान्तं तावदेव। अर्थवान् शब्दः भवति चेत् प्रातिपदिकं भवति। उपगोः उपगु ङस् इत्यपि अर्थवान् एव खलु। अर्थवान् शब्दः अस्ति उपगु इति, तस्मात् सुप्रत्ययो भवति, अतः उपगु इति प्रातिपदिकम्। उपगु अग्रे ङस् प्रत्ययः, सः सुप्। पर इदानीं तस्मात् अग्रे अण् प्रत्ययः क्रियते। केवलम् उपगु इत्यस्मात् अण् प्रत्ययः न क्रियते। तर्हि कथम् इति चेत् तत्र सुप्शिरस्कं प्रातिपदिकं, तस्मात् अपत्यार्थे अण् प्रत्ययो भवति इति तस्य सूत्रस्य अर्थः। अत्र अतः शिरस्थ इति शब्देन मुख्यतया इति वयं स्वीकर्तुं शक्नुमः वा? न न, मुख्यतया इति नास्ति। यथा मेन् सु- इति शिरसि यद् अस्ति तद् तु अस्माकं शरीरे मुख्य अवयवः अस्ति, नास्ति वा? अग्रे अग्रे यथा अरारौ तत्र उरण्ड्रपरः इत्यादि सूत्रभाष्ये अकार अकारस्य गुणवृद्धि, अकारस्य ऋकारस्य गुणवृद्धि अरारौ इति रेफशिरस्का आदेशा भवन्ति इति महाभाष्ये पुरण्ड्रपरः इति सूत्रभाष्ये तत्र रेफशिरस्काः इति उक्तम्। रेफशिरस्काः इत्युक्ते अर् आर्, पुरण्ड्रपरः इति सूत्रेण ऋकारस्य स्थाने तत्र गुणः भवति चेत् अर्, वृद्धिः भवति चेत् आर्, तर्हि तत्र रेफशिरस्काः रेफशिरस्कौ गुण तत्र गुणवृद्धि इति, नाम गुणश्च वृद्धिश्च रेफशिरस्का आदेशाः भवन्ति इति उक्तम्। रेफशिरस्का इत्युक्ते किम्? रेफः अग्रे इत्यर्थः। अर् इत्यत्र रेफः अग्रे, आर् इत्यत्र रेफः अग्रे, तत्र रेफशिरस्काः आदेशाः। नाम रेफम् अग्रे संस्थाप्य अकारः गुणः, रेफम् अग्रे संस्थाप्य आकारः वृद्धिः भवति। तद्वत् अत्रापि सुपम् अग्रे संस्थाप्य प्रातिपदिकं भवति। तस्मात् सुप्शिरस्कात् प्रातिपदिकात् अपत्यार्थे अण् भवति इति तात्पर्यम्। शिरः इति अत्र मुख्यमिति न, अग्रिममिति। इतोपि
कोऽपि प्रश्नः अस्ति? अस्तु, इदानीं प्रक्रियायाम् एकवारं मूलम् एकवारं पठामि। उपगु ङस्य अण् तत्र सुपः लुग् जातः। उपगु अण् इति अस्ति, नकारस्य हलन्त्यं तस्य लोपः, उपगु अ इति अस्ति। इदानीं तद्धिते शुचामादेः इति सूत्रेण आदिवृद्धिः प्राप्ता। एवं अचोन्यनिति इति सूत्रेण अन्त्यवृद्धिरपि प्राप्ता। तर्हि किं करणीयम् इति चेत् आदिवृद्धिः अन्त्योपधावृद्धिः बाधते इति तत्र एकं वार्तिकम् अस्ति। आदिवृद्धिः अन्त्योपधावृद्धिः बाधते इति वार्तिकम्। आदिवृद्धिः नाम तद्धितेषु चामादेः इति सूत्रेण या आदिवृद्धिः विधीयते तद्धितप्रत्ययेषु सा आदिवृद्धिः अचोनिति इति अन्त्यवृद्धिं बाधते। अतः उपगु अ इत्यवस्थायाम् अन्त्यवृद्धिः न भवति। अन्त्यवृद्धिः नाम उपगु इति उकारस्य स्थाने वृद्धिः, तत्र वृद्धिः भवति उपगौ इति भवति। उपगौ अ आवादेशे उपगाव इति स्यात्, अतः अनिष्टं भवति। अतः किमुक्तं, तद्धितप्रत्ययेषु परेषु तद्धितेषु चामादेः इत्येव। तद्धितप्रत्ययं त्यक्त्वा अन्यत्र सर्वत्रापि अचोनिति इत्यस्य अवसरो वर्तते। अतोपधायाः इति वृद्धेरपि अवसरो वर्तते। अतः आदिवृद्धिः अन्त्यवृद्धिं बाधते, उपधावृद्धिं च बाधते इति तस्य वार्तिकस्य अर्थः। अन्त्योपधावृद्धिः बाधते। अन्त्यवृद्धिः इत्युक्ते अचोनिति सूत्रेण विधीयमाना वृद्धिः। वृद्धिः इत्युक्ते अतोपधायाः इति सूत्रेण विधीयमाना वृद्धिः। ते द्वे अपि वृद्धि बाधते आदिवृद्धिः। अतः उपगु अ इत्यवस्थायाम् आदिवृद्धिरेव भवति, अतः औपगु इति भवति। अनन्तरं प्रक्रियायाम् औपगवः इति रूपं साध्यते। तत् किञ्चित् श्वः पश्यामः। तत्र कोऽपि सन्देहः अस्ति प्रष्टुमर्हन्ति तावत्। तत्र अस्मिन् सूत्रे इतोपि महान्तः विचाराः सन्ति, तत् वयं श्वः समापयामः। मूले एव बहवः विचाराः सन्ति। ओके, कोऽपि प्रश्नः अस्ति? तत् किञ्चित् पठामि तर्हि। उक्ताः इति, उक्ताः वक्ष्यमाणाश्च प्रत्ययाः। उक्ताः के उक्ताः? प्राग्दिव्यतोनित्याद्याः औत्सर्गिकाः सामान्यप्रत्ययाः उक्ताः। वक्ष्यमाणाश्च, वक्ष्यमाणाः के प्रत्ययाः? अतैनित्याद्याः वैशेषिकाः नाम विशिष्टाः प्रत्ययाः इति। वास्युरिति समर्थानां प्रथमाद्वा इत्यधिकृतत्वादिति भावः। अपत्यं पौत्रप्रभृतिगोत्रम् इति उत्तरसूत्रव्याख्यावसरे अपत्यशब्दः व्याख्यायते। अपत्यं नाम किं स्वीकर्तव्यम्? अनन्तरापत्यं, गोत्रापत्यं, युवापत्यं, किम् अपत्यं स्वीकरणीयम् इति तदग्रे वक्ष्यते, तदा ज्ञास्यते। औपगवः इति उदाहरणम्। उपगोः अणि आदिवृद्धिः ओर्गुणः उवर्णान्तस्य भस्य गुणः स्यात् तद्धिते। अतः गुणे औपगो अ, अवादेशे औपगव अ। अनन्तरं तत्र प्रकृतिकार्ये विभक्तिकार्ये औपगवः इति रूपम्। अत्र प्रकृत्यैव उपगोः लाभात् अपत्यमेव प्रत्यार्थः इति स्थितिः। प्रकृत्या एव उपगोः लाभात् अपत्यमेव प्रत्यार्थः नाम तस्य अपत्यं, तस्य अपत्यम् इति, तस्य उपगोः अपत्यम्। अतः अपत्यमेव प्रत्यार्थः नाम प्रकृतिः, प्रकृतिः का? प्रकृतिः उपगुः। अतः पुनः तस्यापत्यम् इत्युक्ते तस्यापत्यम् इत्यर्थे अण् प्रत्ययः न, अपत्यम् इत्यर्थे अण् प्रत्ययः। नो चेत् तस्यापत्यम् इत्यर्थे अण् प्रत्ययश्चेत् उपगु उपगोः अपत्यम् इत्यर्थे उपगु शब्दात् अण् प्रत्ययः न स्यात्। पूर्वं किमपि शब्दः अस्ति, कोऽपि शब्दः अस्ति, तस्मात् पुनः
उपगोः अपत्यमित्यर्थे तद्धितप्रत्ययः इति स्यात्, तथा नास्ति। उपगोः इति षष्ठ्यन्तमेव प्रकृतिः, अतः तस्मात् अग्रे पुनः प्रत्ययः, अपत्यार्थे प्रत्ययः। अतः प्रत्ययस्तावत् अण् प्रत्ययस्तावत् अपत्यार्थे, परन्तु पूर्वं किं स्यात् इत्युक्ते षष्ठ्यन्तं पदं स्यात् तावदेव, अतः तस्य इति। यतोहि क्वचित् तत्र भवः, तत्र जातः, तेन रक्तं रागात्, एवं रूपेण तत्र तेन निर्वृत्तम्, एवं रूपेण भिन्न भिन्न विभक्त्यन्तपदानि प्रकृतित्वेन अग्रे वक्ष्यन्ते। अतः केवलम् अपत्याद्यर्थे एव प्रत्ययः। पुनः तेन रक्तम् इति अस्ति, तेन इत्यस्मात् अपि पुनः तेन रक्तम् इत्यर्थेपि पुनः प्रत्ययः इति नास्ति। तत्र भवः इत्यर्थे प्रत्ययः इति न, भवार्थे प्रत्ययः, परन्तु सप्तम्यन्तं पदं भवेत्। तद् अत्रापि उपगोः, उपगोः इति तत्र प्रकृत्या एव लाभात्, प्रकृत्या एव उपगोः इति लाभात् पुनः उपगोः अपत्यम् इत्यर्थे प्रत्ययः नास्ति, अपत्यार्थे एव प्रत्ययः इति तात्पर्यम्। ननु उपगो इति एतत् श्वः पश्यामः, इतोपि विचाराः सन्ति। तत्त्वबोधिन्यामपि षष्ठ्यन्तात् तस्यापत्यं तस्य इति न स्वरूपग्रहणम्, किन्तु षष्ठ्यन्तमात्रोपलक्षणम् इत्याशयेन आह। तस्य इत्युक्ते केवलं तस्य इति तच्छब्दात् अपत्यार्थे तद्धितप्रत्ययः न, तस्य इति तत्र स्वरूप ग्रहणं न कर्तव्यम्, अपि तु अर्थग्रहणं। षष्ठ्यन्तमात्रोपलक्षणं नाम षष्ठ्यन्तशब्दाः ये ये सन्ति ते सर्वेपि स्वीकर्तुं शक्यन्ते। अतः तस्य इत्युक्ते केवलं तस्य इति अस्ति, अतः तच्छब्दादेव अपत्यार्थे प्रत्यो भवति वा इति सन्देहः स्यात्, तद् नास्ति। पञ्चम्यर्थः अध्याहारलभ्यः, तर्हि तस्य अपत्यम् इत्युक्ते षष्ठ्यन्तात् इति कथम् उच्यते, षष्ठ्यन्तस्य इति भवेत् खलु इति चेत् तत्र पञ्चम्यर्थः अध्याहारलभ्यः। तो हि षष्ठ्यन्तात् कृतसन्धेः समर्थानां पदानां मध्ये षष्ठ्यन्तात् कृतसन्धेः समर्थात् प्रातिपदिकादिति अस्ति इति कारणेन पञ्चम्यर्थः अत्र उच्यते षष्ठ्यन्तादिति। अनुकरणात् पञ्चम्याः सौत्रः लुग्वा, अथवा तत्र तस्य इत्यस्मात् पञ्चम्याः नाम तस्य इति एकं पदं, तस्मात् पुनः पञ्चमी विभक्ति प्रत्ययः, यथा इकः इति षष्ठ्यन्तं पदम् इति उच्यते, इकस् इत्यस्मात् सुप्रत्यये इकः इति भवति। तद्वत् अत्रापि तस्य इत्यस्मात्, तस्य इति तत्र शब्दस्वरूपं, तस्मात् अग्रे पञ्चमी विभक्ति प्रत्ययः ङसि प्रत्ययः, तस्य सौत्रः लुक् इति वा तस्य अनुकरणं, तस्य इति षष्ठ्यन्तात् प्रातिपदिकात् नाम तस्य इति षष्ठ्यन्तात् इत्यर्थः, नाम पञ्चम्यर्थः कथं लभ्यते, तस्य इत्यस्मात् ङसि प्रत्ययः, तस्य सुपां सुलुक् पूर्वसवर्णाच्छेयाडाड्या या जालः इति सूत्रेण वैदिकसूत्रेण सुपः लुक् भवति। लुक् भवति चेत् तस्य इति तिष्ठति, तस्य नाम षष्ठ्यन्तात् इति पञ्चम्यर्थः इति तत्र व्याख्यानमस्ति। उक्ताः अण्णादयः अण्ण्यादयः उक्ताः वक्ष्यमाणाः इनादयः इति। ननु उपगुआ इति स्थिते ओः गुणात् परत्वात् अचो निमिति इति वृद्ध्याभाव्यं, गुणस्तु पिचव्यादौ सावकाशः पितृव्यादौ इति स्यात्, पिचव्यादौ सावकाशः कृते च गुणे अवादेशे च अतोपधायाः इति वृद्ध्याभाव्यमिति आह, तत् उक्तमेव। परत्वादिति भावः एतदपि श्वः वदिष्यामि। अतः ननु ननु इति उभयत्रापि कालकलुषायां तत्त्वबोधिन्यां च श्वः वदिष्यामि। ओके, वित्रयं नमस्कृत्य तदुक्ति परिभाग च वैयाकरणसिद्धान्तकौमुदीयं रच्यते। ॐ
सर्वविद्यास्वरूपां शारदां प्रणमाम्यहम्। शारदा